पूर्वोजो देवेभ्यो जातो नमो ऋषाय ब्रह्माये हरि ओं महादेव भूतान्तिरान्तरिक्षकं शान्तिः पृथिवी शान्तिरापः शान्तिरुपकथयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुणं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधे जतो जतः समीहसे ततो नो अभयान् गुरु शन्नः गुरुव्रजाभ्यो भयं नः पशुभ्यः सुरान्तिर्भवतु सर्वाणि शान्तिर्भवतु देवता नमस्कारः नमस्कार कर लीजिए सिद्धश्री महागणाधिपतये नमो नमः श्री लक्ष्मी नारायणाभ्यां नमः श्री उमा महेश्वराभ्यां नमः श्री वाणी हिरण्यगर्भाभ्यां नमः श्री सुनी पुरंदराभ्यां नमः मातृपितृ श्री माता स्मरण कर लीजिए मातृपितृ चरण कमलेभ्यो नमः।